यादिकं प्रयान्ति ते गतिं स्वकं तमेकमद्भुतं प्रभुं निरीहमेश्वरं विभुं जगद्गुरुं च शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं कुयोगिनां सुदुर्लभं स्वभक्तकल्पपादपं समं सुसेव्यमन्वहम् अनूपरूपभूपतिं नतोऽहमुर्विदापतिं प्रसीद मे नमामि ते पदाब्जभक्ति देहि मे। पठन्ति ये स्तवम् इदं नराधरेण ते पदं व्रजन्ति नात्र संशयं त्वदीय भक्तिसंयुताः। ॐ राजाधिराजाय प्रसय्यसायिने नमो वयं वै श्रवणाय कर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भौज्यं स्वराज्यं वैराज्यं पारमेष्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायै स्यात् सार्वभौमः सार्वायुषान्तादापरार्धात् पृथिव्यै समुद्रपर्यन्ताय एकराडिति तदप्येष श्लोको विगीतो मरुतः परिवेष्टारो मरुत्तस्यावसन् गृहे आवीक्षितस्य कामप्रेर्विश्वे देवाः सभासद इति। ॐ विषवातश्चक्षुरुतविषवातो मुखो विषवातो बाहुरुतविषवातस्पात सम्बाहुभियान् धामते सम्पाततरैर्द्या वा भूमे जनयन् देव एकः। ॐ दाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ नमो भगवते उत्तमश्लोकाय नम आर्यलक्षणशीलव्रताय नम उपशिक्षितात्मनुपासितलोकाय नमः साधुवादनिकषणाय नमो ब्रह्मण्यदेवाय महापुरुषाय महाराजाय नमः। श्रीमद्भगवच्चरणचञ्चरीका मुमुक्षुरुपासकाभिमतानुरूप गुणविभवैश्वर्यशीलाद्यनवधिका अतिशया।